सरस्वती मापयन्ति सुतरोदः सरस्वती तु पञ्चदासो देशे भवत्सरितः चामृतस्नानान्ते पुनः शुद्धोदकजलं समर्पयामि। ओम अगुं सुनाते अगुं सुप्रियजतां बरुखः गन्धस्य सोमाम्बतो अच्युतः समर्पयामि गन्धोदकस्नानं समर्पयामि नमः गन्धस्नानं ते पुनः शुद्धोदकजलं समर्पयामि। ओम त्रयायुखं जमगणेः कश्यपस्य त्रयायुखं यद्देवी त्रयायुखं तन्नो अस्तु त्रयायुखं भस्मस्नानं समर्पयामि भगवते साम सदाशिवाय नमः। भस्मस्नानान्ते शुद्धजलस्नानं समर्पयामि भगवते साम सदाशिवाय नमः। नाना परिमलद्रव्यम् ओम यहिव भोगैः प्रजयति बाहुजायाहीति परिबाधमानः स्तग्नो वृषभावायुनारि विधवा पुमा पुमा शब्दं परिपातु विषवत्तः। भगवते साम सदाशिवाय शिवाय नमः। समर्पयामि नाना प्रवृत्तस्नानान्ते पुनः शुद्धोदकजलं स्नानं समर्पयामि। तिरोदकस्नानम् ओम अन्धहवप्रियाधूघता सौघतसवामानो प्राणष्ठयामतिजो हरि स्नानं समर्पयामि भगवते सां सदाशिवाय तिरोदकस्नानान्ते शुद्धजलस्नानं समर्पयामि भगवते सां सदाशिवाय नमः। अथ भस्मस्नानम् ओम इतरार्थाय नमो नमः। ओम अथ विजयास्नानं विजयं धनुः गवर्धिनो विशल्यो बाणवा उताणेशं स्यजाभूरस्याणि खाङ्गदी विजयास्नानं समर्पयामि विद्यास्नानं पुनः सदाशिवाय नमः। प्रतिमोदध्वं पुष्पपतिः वृषोपरि स्वामी सविरुधः पार्श्वनवः पुष्पोदकस्नानं समर्पयामि पुष्पोदकस्नानान्ते शुद्धजलस्नानं समर्पयामि भगवते सां सदाशिवाय नमः। सदाशिवाय नमो नमः। अथ फलोदकस्नानम् ओम या फलानि जा फलाय पुष्पाणि बृहस्पति मुञ्जतुं हस तं फलोदकस्नानं समर्पयामि भगवते सां सदाशिवाय नमो नमः। फलोदकस्नानं च समर्पयामि फलोदकस्नानान्ते पुनः शुद्धोदकजलस्नानं समर्पयामि ओम भगवते सां सदाशिवाय नमः। गंगोदरस्नानं गंगातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायण प्रियमदं गमदापहारं वाराणसी अति भज विश्वनाथं। गंगोदरस्नानं समर्पयामि सुगन्धे पुष्टिवर्धनां मारुवारुकमिव वन्दना मृत्योर्मुच्यमामृतात्। सुगन्धिद्रवस्नानं शुद्धजलस्नानं शुद्धबालः